श्रीबाला त्रैलोक्यविजयकवचं श्रीभैरव उवाच अधुना ते प्रवक्ष्यामि कवचं मन्त्रविग्रहं त्रैलोक्यविजयं नाम रहस्यं देवदुर्लभं। श्रीदेवी उवाच या देवी त्रयक्षरी बाला चित्कला श्रीसरस्वती महाविद्वेश्वरी नित्या महात्रिपुरसुन्दरी तस्याः कवचमीशानमन्त्रगर्भं परात्मकं त्रैलोक्यविजयं नाम श्रोतुमिच्छामि तत्त्वतः। श्रीभैरव उवाच देवदेवी महादेवी बाला कवचमुत्तमं मन्त्रगर्भं परं तत्त्वं लक्ष्मीसंवर्धनं परं सर्वस्वं मे रहस्यं तु गुह्यं त्रिदशगोपितं प्रवक्ष्यामि तव स्नेहान्नाख्येयं यस्य कस्यचित् यद्धृत्वा कवचं देव्या मातृकाक्षरमण्डितं नारायणोऽपि दैत्येन्द्रान् जगानरणमण्डले त्रयम्बकं कामदेवोऽपि बलं शक्रो जगानहि कुमारस्तारकं दैत्यमन्दकं चन्द्रशेखरः अवतीद्रावणं रामो वातापिं कुम्भसम्भवः कवचस्यास्य देवेशी धारणात् पठनादपि स्रष्टा प्रजापतिर्ब्रह्मा विष्णुस्त्रैलोक्यपालकः शिवोऽनिमादिसिद्धिशो मघवान् देवनायकः सूर्यस्तेजोनिर्देवी चन्द्रस्ताराधिपः स्थितः वह्निर्महोर्मिनिलयो वरुणोऽपि दिशां पतिः समीरो बलवालौके यमो धर्मनिधिः स्मृतः कुबेरो निधिनाथोऽस्ति नैऋतिः सर्वराक्षसाम् ईश्वरः शङ्करो रुद्रो देवी रत्नाकरोऽम्बुधिः अस्य स्मरणमात्रेण कुले तस्य कुलेश्वरी आयुः कीर्ति प्रभा लक्ष्मीर्वृद्धिर्भवति सन्ततं कवचं सुभगं देवी बालयाः कौलिकेश्वरी ऋषिः स्यात् दक्षिणामूर्तिः पञ्चिश्चन्द उदाह्यतः बाला सरस्वती देवी देवता त्रयक्षरी स्मृता बीजं तु वाग्भवं प्रोक्तुं शक्तिः शक्तिरुदाह्यता कीलकं कामराजं तु फडाशाबन्धनं तथा भोगा पर्वग सिद्ध्यर्थं विनियोगप्रकीर्तितः अकुलकुलमयन्ती चक्रमध्ये स्फुरन्ति मधुरमधु पिबन्ति कण्टकान् भक्षयन्ति दुरितमपहरन्ति साधकान् पोषयन्ति जयतु जयतु बाला सुन्दरी क्रीडयन्ति ऐं बीजं मे शिरः पातु क्लीं बीजं भ्रुकुटीं मम सौः फालं पातु मे बाला ऐं क्लीं सौः नयने मम आं इं ईं श्रुति पातु बाला कामेश्वरी मम ऊं रुं रुं सदा पातु मम नासापुटद्वयं लुं लुं ऐं पातु गण्डौ ऐं क्लीं सौः त्रिपुराम्बिका ॐ औं मुखं पातु क्लीं ऐं सौः त्रिपुरेश्वरी खं खं गं घं ढं करौ मे सौः ऐं क्लीं शत्रुमर्दिनी छं छं जं झं नं पातु मे कुञ्चिम् ऐ कुलनायिका टं ठं डं ढं नं मे पातु वत्स क्लीं भगमालिनी थं थं दं धं नं मे पातु बाहु सौः जयदायिनी पं फः बं भं मं मे पातु पार्श्वो परमसुन्दरी यं रं लं वं पातु पृष्ठम् ऐं क्लीं सौः विश्वमातृका शं शं सं हं पातु नाभिं भगवत्मृतेश्वरी लं क्षं कटिं सदा पातु क्लीं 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 मातृकेश्वरी ऐं ऐं पातु मे लिङ्गं भगं मे भगगर्भिणी सौः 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 पातु मे ऊरु वीरमाताष्टसिद्धिता सौः ऐं क्लीं जानु मे पातु महामुद्राभिमुद्रिता सौः क्लीं ऐं पातु मे जङ्गे बाला त्रिभुवनेश्वरी क्लीं ऐं सौः पातु गुल्फो मे त्रैलोक्यविजयप्रदा ऐं क्लीं सौः पातु मे पादो बाला त्रयक्षररूपिणी शीर्षादिपादपर्यन्तं सर्ववयवसंयुतं पायात्पादादिशीर्षान्तम् ऐं क्लीं सौः सकलं वपुः ब्राह्मी मां पूर्वतः पातु वह्नो वाराहिकावतु माहेश्वरी दक्षिणे च इन्द्राणे पातु नैऋतौ पश्चिमे पातु कौमारे वायव्ये चण्डिकावतु वैष्णवी पातु कौबेर्याम् ईशान्यां नारसिंहिका प्रभाते भैरवी पातु मध्याह्ने योगिनी तथा सायाह्ने वटुका पातु अर्धरात्रे शिवोऽवतु निशान्ते सर्वगा पातु सर्वदा चक्रनायिका रणे नागकुले द्यूते विवादे
शत्रुसङ्कटे सर्वत्र सर्वदा पातु ऐं क्लीं सौः बीजभूषिता इतीदं कवचं दिव्यं बालायाः सारमुत्तमं मन्त्रविद्यामयं तत्त्वं मातृकाक्षरभूषितं ब्रह्मविद्यामयं ब्रह्मसाधनं मन्त्रसाधनं यः पठेत् सततं भक्त्या धारयेद्वा महेश्वरी तस्य सर्वार्थसिद्धिः स्यात् साधकस्य न संशयः रवो भूर्जे लिखित्वेदम् अर्चये द्वारये ततः वन्द्यामि काकवन्द्यामि मृतवत्सापि पार्वती लभेत् पुत्रान् महावीरान् मार्कण्डेय समायुषः वित्तं दरिद्रो लभते मतिमानयश्रियः य एतद्वारये धर्मं सङ्घामे स रिपूञ्जयेत् जित्वा वैरिकुलं घोरं कल्याणं गृहमाविशेत् बाहो कण्ठे तथा देवी धारयेन्मूर्ति सन्ततम् इह लोके धनारोग्यं परमायुर्यशः श्रियं प्राप्य भक्त्या नरो भोगानन्ते याति परं पदम् इदं रहस्यं परमं सर्वतस्तुतमुत्तमं गुह्यादुह्यमिमं नित्यं गोपनीयं स्वयोनिवत् इति श्रीरुद्रयामले श्रीबाला त्रैलोक्यविजयकवचम्।